नमो भगवते वासुदेवाय। श्रीशुक उवाच अथोऽसुराः प्रत्युपलब्धचेतसः परस्य पुंसः परयानुकम्पया जघ्नुर्भृशं शक्रसमीरणादयस्तां रणेयैरभिसंहताः पुरा। वैरोचनाय संरब्धो भगवान् पाकशासनः उदयच्छद्यदा वज्रं प्रजाहाहेति चुक्रुशुः। वज्रपाणिस्तमाहेदं तिरस्कृत्य पुरस्थितं मनस्विनं सुसम्पन्नं विचरन्तं महामृधे। नटवन्मूढमायाभिर्मायेशान्नो जिगीषसि जित्वा बालान्निबद्धाक्षान्नटो हरति तद्धनम्। आरुरुक्षन्ति मायाभिरुत्सिसृप्सन्ति ये दिवम् तान् दस्योन्विधुनोऽम्यज्ञान् पूर्वस्माच्च पदादधः। सोऽहं दुर्माजिनस्तेऽद्य वज्रेण शतपर्वणा शिरोहरिष्ये मन्दात्मन् घटस्वज्ञातिभिः सह। बलिरुवाच सङ्ग्रामे वर्तमानानां कालचोदितकर्मणां कीर्तिर्जयो जयो मृत्युः सर्वेषां स्युरनुक्रमात्। तदिदं कालरशनं जनाः पश्यन्ति सूरयः न हृष्यन्ति न शोचन्ति तत्र यूयमपण्डिताः। न वयं मन्यमानानामात्मानं तत्र साधनं गिरो वः साधुशोच्यानां गृह्णेमो मर्मताडनाः। श्रीशुक उवाच इत्याक्षिप्य विभुं वीरो नाराचैर्वीरमर्दनः आकर्णपूर्णैरहनदाक्षेपैराहतं पुनः। एवं निराकृतो देवो वैरिणा तथ्यवादिना नामृष्यत्तदधिक्षेपन्तोऽत्राहत इव द्विपः। प्राहरत्कुलिशं तस्मा अमोघं परमर्दनः स यानोऽन्यपतद्भूमौ छिन्नपक्ष इवाचलः। सखायं पतितं दृष्ट्वा जम्भो बलिसखः सुहृत् अभ्यजात् सौहृदं सख्युर्हतस्यापि समाचरन्। स सिंहवाह आसाद्य गदामुद्यम्य रंहसा जत्रावताडयच्छक्रं गजं च सुमहाबलः। गदाप्रहारव्यथितो भृशं विह्वलितो गजः जानुभ्यां धरणीं स्पृष्ट्वा कश्मलं परमं ययौ। ततो रथो मातलिना हरिभिर्दशशतैर्वृतः आनीतोद्विपमुत्सृज्य रथमारुरुहे विभुः। तस्य तत्पूजयन् कर्मयन्तुर्दानवसत्तमः शूलेन ज्वलता तन्तुस्मयमानो हनन्मृधे। सेहेरुजं सुदुर्मर्षां सत्त्वमालम्ब्य मातलिः इन्द्रो जम्भस्य संक्रुद्धो वज्रेणापाहरच्छिरः। जम्भं श्रुत्वा हतन्तस्य ज्ञातयो नारदादृशेः नमुचिश्च बलः पाकस्तत्रापेतुस्त्वरान्विताः। वचोभिः परुषैरिन्द्रमर्दयन्तोऽस्य मर्मसु शरैरवाकिरन्मेघाधाराभिरिव पर्वतम्। हरीन् दशशतान्याजौ हर्यश्वस्य बलशरैः तावद्भिरर्दयामास युगपल्लघुहस्तवान्। शताभ्यां मातलिं पाको रथं सावयवं पृथक् सकृत्सन्धानमोक्षेण तदद्भुतमभूद्रणे। नमुचिः पञ्चदशभिः स्वर्णपुङ्खैर्महेषुभिः आहत्य व्यनदत्सङ्ख्ये सतोय इव तोयदः। सर्वतः शरकूटेन शक्रं सरथसारथिं छादयामासुरसुराः प्रावृट्सूर्यमिवाम्बुदाः। अलक्षजन्तस्तमतीव विह्वला विचुक्रुशुर्देवगणाः सहानुगाः। अनायकाः शत्रुबलेन निर्जिता वणिक्पथा भिन्ननवो यथार्णवे।
ततस्तु राषाढिषु बद्धपञ्जराद्विनिर्गतः साश्वरथध्वजाग्रणीः बभूदिशः खं पृथिवीं च रोचयन् स्वतेजसा सूर्य इव क्षपात्यजे निरीक्ष्य पृतनान् देवः परैरभ्यर्दितां रणे उदयच्छद्रिपुं हन्तुं वज्रं वज्रधरो रुषा स तेनैवाष्टधारेण शिरसि बलपाकयोः ज्ञातीनां पश्यतां राजञ्जहार जनयन् भयम् नमुचिस्तद्वधं दृष्ट्वा शोकामर्षरुषान्वितः जिघांसुरिन्द्रं नृपते चकार परमोद्यमम् अश्मसारमयं शूलं घण्टावद्धेमभूषणम् प्रगृह्याभ्यद्रवत्क्रुद्धो हतोऽसीति भितर्जयन् प्राहिणोद्देवराजाय निनदन् मृगराडिव तदापतद्गगनतले महाजवं विचिच्छिदे हरिरिषुभिः सहस्रधा तमाहनन् नृपकुलिशेन कन्धरे रुषान्वितस्त्रिदशपतिः शिरोहरन् न तस्य हि त्वचमपि वज्र ऊर्जितो बिभेदयः सुरपतिनौजसेरितः तदद्भुतं परमतिवीर्यवृत्रभित्तिरस्कृतो नमुचिशिरोधरत्वचा तस्मादिन्द्रो बिभेच्छत्रोर्वज्रः प्रतिहतो यतः किमिदं दैवयोगेन भूतं लोकविमोहनम् येन मे पूर्वमद्रीणां पक्षच्छेदः प्रजात्यजे कृतो निविशतां भारैः पतत्रैः पततां भुवि तपःसारमयं त्वाष्ट्रं वृत्रो येन विपाटितः अन्ये चापि बलोपेताः सर्वास्त्रैरक्षसत्वचः सोऽयं प्रतिहतो वज्रो मया मुक्तोऽसुरेऽल्पके नाहं तदा ददे दण्डं ब्रह्मतेजोऽप्यकारणम् इति शक्रं विषीदन्तमाहवागशरीरिणी नायं शुष्कैरथो नार्द्रैर्वधमर्हति दानवः मयास्मै यद्वरो दत्तो मृत्युर्नैवार्द्रशुष्कयोः अतोऽन्यश्चिन्तनीयस्ते उपायो मघवन्नृपोः तान् दैवीं गिरमाकर्ण्यमघवान् सुसमाहितः ध्यायन् फेनमथा पश्यदुपायमुभयात्मकम् न शुष्केण न चार्द्रेण जहारनमुचेः शिरः तन्तुष्टुवुर्मुनिगणामाल्यैश्चावाकिरन् विभुम् गन्धर्वमुख्यौ जगतुर्विश्वावसुपरावसु देवदुन्दुभयो नेदुर्नर्तक्यो न नृतुर्मुदा अन्येऽप्येवं प्रतिद्वन्द्वान् वाय्वग्निवरुणादयः सूदयामासुरस्त्रौघैर्मृगान् केसरिणो यथा ब्रह्मणा प्रेषितो देवान् देवर्षिर्नारदो नृपा वारयामास विबुधान् दृष्ट्वा दानवसंक्षयम् नारद उवाच भवद्भिरमृतं प्राप्तं नारायणभुजाश्रयैः श्रिया समेधिताः सर्व उपारमत विग्रहात् श्रीशुक उवाच संयम्यमन्युसंरम्भं मानयन्तो मुनेर्वचः उपगीयमानानुचरैर्ययुः सर्वे त्रिविष्टपम् ये वसिष्ठारणे तस्मिन्नारदानुमतेन ते बलिं विपन्नमादाय अस्तं गिरिमुपागमन् तत्राविनष्टावयवान् विद्यमानशिरोधरान् उशना जीवयामास सञ्जीविन्या स्वविद्यया बलिश्चोशनसा स्पृष्टप्रत्यापन्नेन्द्रियस्मृतिः पराजितोऽपि नाखिद्यल्लोकतत्त्वविचक्षणः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे देवासुरसङ्ग्रामे 11. सर्वत्र गोविन्दनामसङ्कीर्तनम्
ಗೋವಿಂದ ಗೋವಿಂದ.